Okay. शुक्लांबरधरं विष्णुं शशिवर्णं सदुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरङ्करविराजितचङ्गचक्रकौमोदकी सरसिजं करुणासमुद्रं रातासकायमधिसुन्दरमन्दहासं वातालयेशं मनिषं प्रतिभावयामि। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं भगवद्महिमानुवर्णनम्। सान्द्रानन्तावबोधात्मकमनुभवमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमसदसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्त्वाद्वत्पादिसाक्षात् गुरुभवनपुरे अन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया अस्तलप्ते यदन्यत् तन्वा वाशाद्या वा भजति बदजनक शुद्रैव स्फुटेयम्। एते तावत् वयन्तु स्थिरधर मनसा विश्वपीडावहत्यै निःशेषात्मना मेनं गुरुपवनपुराधीष्टमेश्वराश्रयामः। सत्त्वय्यत्यत् पराभ्याम परिकलनतो निर्मलन्तेन तावत् भूतेन्द्रियैस्ते वपुरिति बहुच श्रीयसे व्यासवाक्यम्। तत्स्वसत्त्वात्यतच्चातित परसुखसिद्गर्भ निर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे शुक्रे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि शुभकदमे निर्मल ब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मानो निष्कलस्त्वं सकल इति वसत्वत् कलास्वेव भूमन्। निर्व्यापारोऽपि निष्कराणमजबसे यत्क्रियामीक्षणाख्यां तेनैवोतेति लीना प्रकृतिरसति कल्पाभिकल्पाति काले तत्यासंशुन्तमंशं कमिपि तद्द्रोयदायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिम विभावकुण्ठ वैकुण्ठरूपम्। दग्धे प्रत्यक्रधाराधर ललित कलायावलिकेलिकारं लावण्यस्यैकसारं सृक्तिजनदृशां पूर्णपुण्यावतारं लक्ष्मी निच्छङ्कलीला निलयनममृतयसन्त सन्तोषमन्तः सिञ्चिच्चञ्चित्तकाणा वपरनुकलये मारुताकारनाथ। कष्टाते सृष्टिश्रेष्ठा बहुधर भव केतावका जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने। नो चे जीवा कथवा मधुररतमितं त्वत्पुच्चित्रसाद्रं नेत्रैः श्रोत्रैः च भीत्वा परमरससुधाम्बोधिभूरे रमेरन्। नम्राणां सन्निधत्ते सततमपि पुरस्तैरणप्यार्तान् अप्यर्थन् कामान् जस्रं वितरति परमानन्द सान्तारङ्गदिञ्च इत्तन्निशेषलभ्ये निरवधिकबलपारिजातो हरे त्वं
शुद्ध्रन्तं चक्रवारी द्रुमम् अभिलषति व्यर्थमार्तिव्रजोऽयम् कारुण्यात् काममन्यं तदधि खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्याधीशतेऽन्ये जगदि परजने स्वात्ममनोऽभीश्वरस्त्वं त्वय्युच्चरैरारमन्ति प्रपतिमधुरे चेतनास्पीदभाग्याः त्वं चात्मा राम एव यदुलगुणगणाधार चौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनयमनं विश्वदेचोहराणां तेजःसंहारि वीर्यं विफलमभियशो निःस्पृहैक्षोपगीतम् अङ्कासङ्काशता सीरलकिल विदसि नग्वाभिते चङ्गवार्ता तत्त्वादाकारवाचिन्मुरहर भगवत्सप्त मुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानवर्णनं नाम प्रथमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम्। सूर्यस्पर्तिकिरीटमूर्धवतिलक परोत्पातिपालान्तरं कारुण्याकुलनेत्रमात्रसलितोल्लासं सुनासापुटं गण्डोत्यन्मकराभकुण्डलयुगं गण्डोज्ज्वलत्कौस्तुभं त्वत्रूपौ वनमाल्यहारपडलस्येवस्य दीप्रं भजे केयूराङ्गदकङ्गणोत्ममकारत्नाङ्कुलीयाङ्कितः श्रीमत्पागुसदुष्कशङ्कद्गदाशङ्कारि पङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्विधिपतां मूर्तिं तावार्तिच्चितम् यत्रैलोक्यमकीयशोभीमकितं सम्मोहनं मोहनात् गान्तं कान्तिनितानतोऽभिमधुरं माधुर्य दुर्याधभी सौन्दर्योत्तरतोऽभि सुन्दरतरं तत्रूपमाश्चर्यतोऽभियाश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो दद्दान्द्रं मधुरात्मकौ तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरधरन्नास्ते स्वभक्तेष्वपि तेनाश्रया पदकष्टमच्युत विपो तत्रूपमानो जगब्रह्मस्थैर्यमया ता च फलाच् साबल्यवर्तोदभूत् लक्ष्मीस्तावकरामनीयकहृतैवेयं परेष्वस्तिरेति यस्मिन्नन्यतपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एत्वद्ध्यानगुणानुकीर्तनरसा शक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितः परस्ताव दद्दादरा एवं बोधमनोज्ञदा नवसुता निष्यन्स सन्तोहनं त्वत्रूपं परचित्रशयानमयं सेतोहरं शृण्वतां सत्यप्रेरयते मदिमदयते रोमाञ्चयत्यङ्ककं व्यासिञ्चत्यभिषीतपाष्पविसरैरानन्दमुच्चोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् पृचोत्तमतरो योगीश्वरै गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रक्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषै लभ्या रमावल्लभ निष्कामं नियतस्त्वधर्मचरणं यत्कर्म योगापितं तद्दूरेत्यफलौ यथौपनिषत्
ज्ञानोपलभ्यं पुनः तत्त्वया व्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रमोत्मकभक्तिरेव सततं स्वादीयसि श्रेयसी अत्यायासकराणि कर्म पडलान्याशर्य निर्ययन्मलाः बोधे भक्तिपदो तवाभि उचिततामायान्ति किं तावता क्लिष्ट्वा तर्कपदे परं तव वपुर्ब्रह्माख्यमन्ये पुनः चिद्दाध्रवतं ऋते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वत्भक्तिस्तु कदा रसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती सत्यसिद्धिगरी जयत्यभिविपो सैवास्तु मे त्वत्पदप्रेम प्रौढीरसार्द्रता धृततरं वातालयदीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रधानच्छ भक्तिप्रार्थना च पठन्तो नामानि प्रमदपरसिन्धौ निबतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिरचितान् कथक्लिष्टं कष्टं तव चरणसेवा रसप्रेभ्यग्नाशक्तं चित्तं भवति पदविष्णो कुरुधयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहङ्कायं कायं कुहचन विवस्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन् धनुप्रथां मदीयक्लेशोगप्रशमनदशा नाम कीयती न के लोकेऽस्मिन्ननि च मयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखकदिमसक्ता विदधते मुनिप्रौढारूढा जगति कलिकूडात्मकदयः भवत्पादाम्बोजस्मरणविरुचो नारतमुखाः चरन्ति स्वैरं सतत परिनिर्बाधपरिचित् सतानन्दाद्वैतपरसर परिमग्ना किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघन्नलु हृत्ति सन्देहकनिका न चेत् व्यासस्योक्तिस्तव च वचनं नैकमवचक भवेन्मिथ्यारत्या पुरुषवसनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वत्कुणरसात् किमप्यारूढा चेत्तखिल परितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधयमिलन् महानन्दा त्वयिदं दिशति किमिद प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिचते भूजनवितौ भवन्मूर्त्या लोके नयनमदते पादतुलसी परिक्राणे क्राणं श्रवणमपि ते चारुचरिते प्रबोधादिव्याधिप्रसभचलिते मामकहृती द्वितीयं तद्रूपं परमशुकचित्रूपमुदीयात् उदञ्चत्रो माञ्चो कलिदबहु हर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुत्केकाधीश त्वयि खलु पराञ्चोभिसुखिनः
भवस्नेही सोऽहं सुभग परिदप्ये च किमितम् अकीर्तिस्तोमाद्भूत् कदपारं प्रशमयन् भवद्भक्तो तं संजडिति कुरु मां कंसदमन किमित्तेर्भूयोऽभिस्तवै करुणायावदुदियात् अहं तावत्तेव प्रगितविविधार्थप्रबलपितः प्रक्लुप्ते पाते वरदतव नेष्यामि दिवशान् यदा शक्तिव्यक्तं नन्दिनुति निषेवा वृषयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थनार्चेति तृतीयं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगचित्तिवर्णनं च कल्यतां मम कुरुष्व तावती कल्यते भवदुपासनैयया अष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढादिभिर्यमैराप्लवादिनिम नियमै च भाविपाविताः कुर्मके दृढममि सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्त्रनुचिन्त्य सन्ततं प्राणवायुमयि निर्मलाः इन्द्रियाणि विषया तदा बहृदयास्मके भवतु पासनोन्मुखाः अस्फुटे वपषिते प्रयत्नः दारमेयदिषणा मुहुर्मुहुः तेन भक्तिरसमन्दराद्रथाम् उद्वमेव भवतङ्करि चिन्तकाः विस्फुटा वयवभेदसुन्दरं त्वत्त्वभुः सुशीरशीलना वशात् अश्रमं मनसि चिन्तयामहे ध्यानयोग निरदाद्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मद्रता हृदात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देवपासते तत्समास्वतनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरदपच्युतौ आरभे मगिच तारणादिकम् इत्थमप्यसन निर्भरोल्लसद्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितङ्गताः सञ्चरेम सुखनारदादिवत् त्वत्समाधिविजये त्वय पुनर्मङ्क्षुमोक्षर्षिकक्रमणेव योगवश्यमनिलं षडाशरैरुन्नदत्यत शुंशनया शनैः लिङ्कतेकमभि सन्त्यजन्नतः लीयते त्वयि परो निराग्रहः ऊर्ध्वलोककुदिकीदिमूर्तदस्सार्थमेव करणै निरीयते अग्निवासरवलर्षपक्षकैरुद्धराय न जुषास दैवतैः प्रापितो रविपदं भवत्परः मोदवान् धृतपदान्तमीयते आस्तितोदमकरालये यथा शेषवक्त्रदहनोष्मणार्त्यते ईयते भवदुपाश्रयस्तथा वेदसः पदमदः पुरैव वा तत्र वा तव पते तव वसन् प्राकृतप्रलययेदि मुक्ततां स्वेच्छया खलु पुराभिमुच्यते संविभित्य जगदण्डमोजसा सत्यशक्षितिपयोमहो निलद्यये महत्प्रकृति सप्तकावृतीः तत्तदात्मकतया विशंसुकी यादिते पदमनावृतौ विपो अर्चिरादिगतिमीदृशीं व्रचन् विच्युतिन्न भजते जगत्पते चच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्
इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। हत पंचमं दशकम् विराट पुरुषोत्पत्ति वर्णनम्। व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक् प्राकृत प्रक्षये मायायां गुणसाम्यरुद्ध विकृतौ त्वयैया कथया लयम् नो मृत्युच्च तदामृतं च समभून् नानो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यदा किल परानन्दप्रकाशात्मन् कालकर्म गुणा च जीवनिवहा विश्वं च कार्यौ विपो चिल्लीलारतिं मे युषत्वयि तथा निर्लीनतामया युयुः तेषां नैव वदन्त्य सत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं चद्विभुरातकालविगता वीक्षांसि सृषात्मिकां बिभ्राणे त्वयि सुक्षुभे त्रिभुवनी भावाय माया स्वयं माया तत्खलु कालशक्तिरखिला दृष्टं स्वभावाभि च प्रातुर्भूय गुणान् विगास्य विदुदुस्तस्या सगाय क्रियाम् माया सन्नितो प्रविष्टबभुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽभिनैवापरग कालादिप्रतिबोधिता भवता संयोजिता सस्वयं माया सा खलु बुद्धिदद्भमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मको बीजमहान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् कल्निर्विकल्पमकमित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधगमहन् तत्त्वन्महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोदिबहुलं विष्णो भवत्प्रेरणात् शोकं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिकः भूयस्तैजय तामसा विधिभवन्नाद्येन सद्वात्मना देवान् इन्द्रियमानिनो कृतदिशा वादार्क पार्श्वश्विनः वह्निरान्त्रायुतमित्रकान् विदुविदुश्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृद्ध्यन्वितं तच्चान्तःकरणौ विभो तव बलात् सद्वांश एवासृजत् जातस्दैजसतो दशेन्द्रियगणस्तत्तामसां सात्मुनग तन्मात्रन्नभसे मरुत्पुरपते सप्तो जनित्वद्बलात् शब्दाद्वेम ततः सजर्जित विपो स्पर्शं तदो मारुतम् तस्मात् रूपमतो मगो दशरसं तोयं च कन्तं मही एवं माधव पूर्वपूर्वकलनाद्याद्यात्याध्यात्म्यधर्मान्वितं भूतग्राममिवं त्वमेव भगवन् प्रकाशायस्तामसात् ये ते बोधगणा तदेन्द्रियगणा देवा च जादा पृथक् नो चे कुर्भुवनाण्डनिर्मितौ देवैरमीभिस्तथा त्वन्नानाविधशूक्तिभिर्नुद्गुणस्तद्वान्यमून्या विशन् श्रेष्ठा शक्तिमूर्त्यतानि घटयन् हैरण्यमण्डौ विधाः अण्डं तत्खलु पूर्वसृष्टसलिले दिष्टं सहस्रं समाः
निर्बिन्दनकृदाशाच्चतुर्दश जगद्रूपौ विराडाह्वयं सागस्त्रैकरपादमूर्धनिवहैर्निक्षेषजीवात्मकः निर्पादोऽसि मरुत्पुरादिपसमां त्रायस्य सर्वामयात्। इति श्रीमन्नारायणीये विराट पुरुषोत्पत्ति वर्णनम नाम पंचमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ षष्ठं दशकं विराट्देहस्य जगदात्मत्ववर्णनम्। एवं चतुर्दश जगन्मयताङ्गदस्य पातालमीशदवपादतलौ वदन्ति पादोत्वदेशमपि देवरसातलन्ते कुल्पत्वयं खलु महादलमत्पुतात्मन् जङ्गे दलादलमतो सुदलं च झानु किञ्चोरुभाग युगलौ वितलातले त्वे शोणीतलं जगणमम्बरमङ्गनाभिः वक्षशक्रनिलयस्तव चक्रपाणि पाणि तव चक्रपाणि क्रीवामगस्तव मुखं च जनस्तवस्तु पालं चिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरभ्यन्नयनिवृत्तवपुषो भगवन् नमस्ते तवद्ब्रह्मयि रन्ध्रपदमीश्वर विश्वगन्त सन्तांसि केशवगणात् तव केशपाशक उल्लासिसिल्लि युगलं दुर्गिणस्य खेहं पक्षामाणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचनाच्च कटाक्षमोक्षः कर्णौ दिचो वियुगलं तव नासिके त्वे गोभद्रवेभे च भगवन्नदरोत्तरोष्टौ तारागणच्च दशनाप्शमनच्च दंष्ट्रा मायाविलाससहितं स्वसितं समीरक जिह्वाजलौ वचनमीच शकुन्दभक्तिः सिद्धादयस्वरगणा मुगरन्तमग्निः देवा भुजास्तनयुगं तव धर्मदेवः पृष्ठन्तु तव पृष्ठन्त्वधर्महिगदेव मनसुधांशुः अव्यक्तमेघहृदयाम्बुजमम्बुजाक्ष कुक्षिसमुद्रनिगवा वसनन्तु सन्ते क्षेब प्रजापतिरसौ कृष्णनौ च मित्रः श्रोणीस्थलं मृगणा पदयो नगास्ते सत्युष्ट्रसैन्तवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्ज बाहू चारुरुयुग्म चरणं करुणाम्बुधे ते संसारचक्रमयि चक्रदक्रियास्ते वीर्यं मगासुरगणो दिगुलानि चैलाः नाट्यसरिसमुदय तरवच्च रोम जियादितौ वपुरनिर्वशनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः सत्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्दिरोगान्। इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अतः सप्तमं दशकं हिरण्यगर्भपत्तिवर्णनं वैकुण्ठदर्शनं च एषं देवचतुर्जदात्मकजगद्रूपेण जातः पुनः तस्योत्पं खलु सत्यलोकनिलये जादोऽसि तादा स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकम्
यो विस्फीतरजो विकार विकसन् नानासिक्सृक्षारसः सोऽयो विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत् त्वं जगतां पदे दबदबेत्येवौ हि वैश वैहायसीं वाणीमेनमचिश्रवश्रुतिचुकां कुर्वत् तव प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीशितवता वाक्यार्थमुत्पश्यता दिव्यो वर्षसहस्रमाततपसा तेन त्वमाराधितः तस्मै दर्शिनवानसि स्वनिलयौ वैकुण्ठमेकात्पुतम् माया यत्र कदा विनो विकृते पादे जगत्प्रियो बहिः शोकक्रोधविमोहसात्त्वसमुखा भावास्तु दूरं गताः चान्त्रानन्तझरी च यत्र परमज्योतिप्रकाशात्मके तद्धेतामविपावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्बुधा हरिमनिष्यामावताग दिविषः नानाभूषणरत्नदीपितदिशो राजत् विमानालयाः भक्तिप्राप्त तदा विदोन्नतपदा दीव्यन्ति दिव्या जनाः तद्धेधाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधू जनैः अभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृदयगात्रलतया विद्योदिता शान्तरा त्वत्पादाम्बुजसौरपैककुतुकाल् लक्ष्मी स्वयं लक्ष्यते यस्मिन् विश्वमयनीय दिव्यविभवं दत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनात्यासितं भास्वत्कोटिलसत्क्रीडगडगात्या कल्पदीप्राकृती श्रीवत्साङ्कितमात्तकौसुभमणिच्छायारुणं कारणं विश्वेशां तव रूपमैषतवितिस्तद्दे विभो पातु मे कालाम्बोधकलाय कोमलरुचि चक्रेण चक्रन्तिशाम् आरुण्वानमुदरा मन्दहसि तिष्यन्तः प्रसन्नाननं राजद्गम्बुकतारि पङ्कजधर श्रीमत्भुजामण्डलं सृष्टुदुष्टिकरौ वपुस्तव विपो मत्रोगमुद्वाशयेत् दृष्ट्वा सम्प्रमकमलभू त्वत्पादपादोरुहे हर्षावेशवं हर्षावेशवसम्पतो निबदित प्रीत्या कृतार्थी भवन् ज्ञानास्येव मनीषितं मम विपो ज्ञानं तथा पादय द्वैताद्वैतभवत्स्वरूप परं विद्याशिष्टतं त्वां भजे आदाम्रे शरणबिम्रमततम् अस्तेन अस्ते पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि संज्ञायते इत्याभाष्य चिरं प्रदोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुतरैः स भगवन्नुल्लास योल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च
एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यदिमे लब्धजन्म ब्रह्मा भूय त्वत्त एवाप्यवेधान् सृष्टिं चक्रे पूर्णकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिदा च रजनीर्बहुचो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमुहूर्तोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्भ्रामकल्पजनुषां च परायुष्यां तु सुप्तप्रबोधनसमाप्ति तदाभिसृष्टिः पञ्चाशदप्तमधुना स्वयोत्तरूपम् एकं परार्थमधिवृत्य हि वर्ततेषु तद्भ्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासाम् दिनावसानेत्तसरोजयोनिः सुषुप्तिकामत्वयि सन्निलिल्ये जगद्दिशध्वजडरं समीयुः ततेतमे कार्णवमास विश्वम् तदैव वेशे पनिराजिशेषे जलैकशेषे भुवनेन स्मशेषे आनन्दसान्त्रानुभवस्वरूपः स्वयोगनिद्रा परिमुत्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलाथौ त्वया प्रसुप्तं परिषुप्तशक्तिव्रजेन दद्रा किल जीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिप्रथमप्रभुक्ता प्रबोधयत्वां किल विश्वनाथ विभूत्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्तुतीतेषु विश्वेषु तथा दृष्टिम् तत्त्वदीया तयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् ततेततं पूरुगकुट्मलन्ते कलेबरा तोयपदे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वतामविर्ध्वान्तमलन्यकृन्दन् न्यङ्कृदन्तत् सम्पुल्लपत्रे नितराव विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सबद्मजन्माभितिराविरासीत् स्वयं प्रपुत्ताखिलवेतराशिः अस्मिन् परात्मिन् अनुपात्मकल्पे द्वमित्तमुक्तापितपद्मयोनिः अनन्तभूमामवरोकराशिं निरिन्ति वातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितितस्कमलोद्भवत्तव हि नाभिपङ्केरुहे कुतस्विदितमं बुधात् उदितमित्यनालोकयन् दधीक्षणकुतूहलात् प्रतिदिशौ दाननः चतुर्वदनतामगात् विकसतष्टदृष्ट्यम्बुजाम् मकार्णवविकूर्णितं कमलमेव तत्
केवलं विलोक्य तदुपाश्रयन्तवदनुन्ते नालोकयन् कैयेष कमलोदरे मगधि निःसहायोग्यहं कुतस्विदित्तमम्बुजं समजनीति चिन्तात्मकात् अमुष्यैः सरोरुरुक् किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नाल रन्ध्रात्मना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमधिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विबलमार्गगो मार्गयन् प्रयस्य सत्त्वःसरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाकृतिः समाधिफलमादते भवदनुग्रहैकाग्रही च तेन परिवत्सरै दृढसमाधिबन्धोल्लसत् प्रबोध विशदीकृतश्च खलु पद्मिनी सम्भवः अदृष्टशरमभद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परिदुष्टधीर्भुजगभोग भागाश्रयम् किरीटमकुडोल्लसत्कडगहारकेयूरमणिस्फुरित मेखलं सुबरीवीतपीताम्बरम् कलाय कुसुमपरमं कललोलसत्कौस्तुभं वपुस्ततै भावये कमलजन्मने दर्शितम् श्रुतिप्रगरदर्शितप्रसुरवैभव श्रीपते हरे जय जय प्रभो पदमुभैष्विदिष्टया दृशोः कुरुष्वति यमासु मे भुवननिर्मितौ कर्मटाम् इति द्रुहीणवर्णितस्वगुण पंहिमा पाहि माम् लभस्व भुवनत्रयीरचनदक्षतामक्षतां गृहाणमदनुग्रहं कुरु तवच्च भूयो विते भवत्वकिल साधनी मयि च भक्तिरत्युद्गडा भवत्किल साधनी मयि च भक्तिरुद्गुड इद्युर्यकिरमादता मुदितचेदसौ वेदसम् चदं कृततपः ततः सकलु दिव्यसंवत्सरान् अवाप्य च तपोबलम् अधिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि बङ्गचौ वायुना भवत्बलविजृम्भितः पवनपादसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रवृत्ते प्रजानिर्मितो तथापि कृपा परे कुरु मरुत्पुराधीश्वर त्वमासु परिभागि मां कुरु दयोक्षतैरीक्षतैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते हत दशमं दशकं सृष्टिवैविध्यवर्णनं वैकुण्ठवर्तितफलोदभवत्प्रसादात् अम्बोजयोनिरसृजत् किल जीवदेहान् तास्नूनि बुरूहमयानि तदाधिरच्छां जातिं मनुष्यनिवहानपि देवभेदान् नित्याग्रगास्मिमितिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविदां स सृष्ट्वा उद्दाम तामसपदार्थवित्तानदोनक तेने त्वदीयशरणस्मरणौ विशुद्ध्यै
तावत् सजर्ज मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानः त्वत्पादभक्तिरसिका जगुरुर्नवाणी तावत् प्रकोपमुदितं प्रधिरुन्दतोऽस्य प्रूमत्यदोजनिमृतो भवतेकदेशक नामानि मे कुरु पदानि च हा विरिञ्जन् इत्येत्यातौ रुरोत किल तेन स रुद्रनामा एकादशाक्वयदया च विपिन्नरूपं रुद्रौ विताय दयिता वनिधा शतद्वा तावन्त्यतत्त च पदानि भवत्प्रणुन्नः प्राह प्रजावृषणाय च चादरन्तम् रुद्राभिसृष्टपयदाकृतिरुद्रशङ्ख सम्पूर्यमान भुवनत्रयभीदचेताः मामा प्रजा ससृज तपश्रमङ्गलाये ध्यासिष्टतं कमलभूर्भवदीरितात्मा तस्यात सर्करसिघस्य मरीचिरद्रिः दद्राङ्गिराकृतमुनिः पुलस्त्यक अङ्गादजायत भृगुच्च वसिष्ठदक्षौ श्रीनारदच्च भगवन् भवदङ्घ्रिदासः धर्मादिकानपि सृजुन्नतकर्तमं च वाणीं विदाय विधिरङ्गजचङ्कुलोऽभूत् त्वत्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितच्च विररामतमो विमुञ्चन् वेदान् पुराणनिवनानपि सर्वविद्याः कुर्वन् निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय च सर्गवृद्धिम् अप्राणुवंस तव पदाम्बुजमाश्रितोऽभूत् जानन् पायमददेकमजो विभज्य त्रिपुंसभावममजन् मनुतद्वदुभ्याम् ताभ्यां च मानुषकुलानि विवर्तयं त्वं गोविन्दमारुदपुरेश गोविन्दमारुदपुरोषनुरुन्दिरोहान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकादशं दशकम् जय विजय चापवर्णनं हिरण्यकशिपु हिरण्यात्पत्तिवर्ण हिरण्यात्योक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्तमाने कदा विदिव्यासनगात्यशस् क्रमेण सर्गे परिवर्तमाने कदापि दिव्यासनगादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेश मनोजनैः श्रेयसघाणनात्यैः अनेकवापी मणिमन्दिरैः च अन अनोपमन्तं भवतो निकेतं मुनीश्वरा पुरापुरदीदक्षयाः भवद्दितृक्षून् भवनौ विविक्षून् तवास्तौ जयतान् विजयोऽभ्यरुन्धाम् तेषां च चित्ते पदमापकोपक सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ यां दैत्यकदिं भजेतम् इति प्रसौतौ भवदा स्त्रियौ तौ हरिस्मृतिर्नोऽस्मिति नेमतुस्तान्
तदेदजाज्ञाय पवानवाप्तः सकैव लक्ष्म्या भगिरम्बुजाक्ष गगेश्वरां सार्पिता चारुबाहुः आनन्दयं सतानभिराममूर्त्या प्रसाद्य कीर्तिस्तुवतो मुनीन्द्रान् अनन्यनाथावदपाशदौ तौ सम्भ्रभयोकेन भवैत्रिभिर्माम् उभेदमित्यातकृभन्यकादीः द्वितीयपृथ्यावद कश्यपात्तौ सुरारिवीरा उदितौ दितौ सन्त्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुकिलैकः परो हिरण्याक्ष इति प्रदीतः उभौ भवन्नादमशेषलोकम् वृषानेन्द्रुन्तां निजवासनान्तौ तयोर्हिरण्याक्षम् अगासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्षमां सलिले निजं निमन्य चचार गर्वात् विनतन् गतावान् ततो जलोचा सदृशं भवन्तं निशम्य बभ्राम कवेश्यं स्वां भक्तैकदृशयस्य कृपानिधे त्वं निरिन्दिरोगान् मरुदालयेश इति श्रीमन्नारायणीये जय विजय चापवर्णनं हिरण्यकस हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकम् वराभवतारवर्णनं भूमियुद्धरणवर्णनं च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापचरणं भवदङ्घ्रिसेवा दुष्टाशयं मुनिजनै सकसत्यलोके कष्टं प्रजाजा सृजदधि मय्यवनिर्निमग्ना तानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष गदितो मनुना स्वयम्भूः अम्बोरुहाक्ष तव पादयुगौ विचिन्तिन्धीत् आहा विभो जलमहं नियभिमं पुरस्तात् अद्याभिमज्जति मही किमं किमहं करोमि इत्थं दुदङ्घ्रियुगलं चरणैकतोऽस्य इत्थं दुदङ्घ्रियुगलं चरणैयतोऽस्य नासापुडा समभव शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्ताद् भूयोदकुम्भिसदृशः समजृम्भतास्त्वम् अप्रेददाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिकरात् सगसूनिभिः स्वयैः को वा वसिन्त्य महिमा किडिरित्तितो मे नासापुटात् किमभवेदजितस्य माया इत्थौ विचिन्तयदि दादरि चैलमात्रः सत्यो भवन् किल जगर्जित घोरघोरम् तन्ते निदानमुपकर्ण्य जनस्तभस्ता सत्यस्थितिदा च मुनयो नुनुर्भवन्तम् तत्स्तोत्र अर्षुलमणा परिणत्य भूयक तोया चयौ विपुलमूर्धिरवादरस्त्वम्
ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्गमुखकोरकोनक प्रोक्षिप्तवालधिरिवाङ्मुखकोरकोनक दूर्नप्रतीर्णजलतः परिपूर्णतक्ष्णा सोऽध्रून्मुनीन् शिचिरयन्नवदेरि तत्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविच्य भीषणरवेण रसातलस्तान् आगम्बयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वा ददैत्य हदकेन रसातलान्ते संवेशितान् जडदिगूढकिडिर्विभो त्वम् आपादकान् विगणन्यसुरारिकेठान् दंष्ट्राङ्कुरेण वसुताम तथा सलीलम् अभ्युत्तरणं ततरां दशनाक्रलग्नमुत्ताङ्कुराङ्गित इवाधिगभीवरात्मा उद्धूतकोरसलिजा जलतेरुदञ्जन् क्रीडावरागवपुरीश्वर पाहि रोहात् इति श्रीमन्नारायणीये वराह अवतार वर्णनं भूमि युद्धर्न वर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते हथ त्रयोदशं दशकं हिरण्याक्षवतवर्णनम् हिरण्याक्षं तावत् वरद भवदन्वेषणपरं शरन्तं सांवर्ते पयसि निज जङ्घापरिमिते भवद्भक्तो गत्वा कपटपडुदीर्नारदमुनिः शनैरुचे नन्दन् धनुजमभिनिन्दं तव फलम् समायावी विष्णुररदि भवदीया वसुमती प्रभो कष्टं कष्टं किमितमदि तेनाभिगदितः न तन्क्वासौ क्वासा विधिः स मुनिना दर्शितपदक भवन्तं सम्प्रापत्तरणिधर मुन्द्यन्त मुदघात् अगो आरण्योऽयं मृग इति असन्तं बहूधरैः तृप्तैर्विद्यन्तं दिशिसुतमवज्ञाय भगवन् मगीं दृष्ट्वा दंष्ट्राशिरसि सगितां स्वेन मगसा वयोदावादाय प्रसभमुद युक्ता पृथवितौ गतापानौ दैत्ये त्वमभिः गृहीतोन्नत गतः युद्धेन क्रीडन् घटघटरवोत्कुष्ठवियता रणालोकौ सुख्यान् मिलति सुरसङ्गे धृतममुं निरुन्ध्यासन्ध्यातप्रथममिति धात्रा जगदिशे कतोन्मर्ते तस्मिंस्तव खलु गतायां तिथिभुवः गतागादात् भूमौ झटिति पतिताय महग भोगः मृदुस्मेरास्य त्वं धनुजकुल निर्मूलचनं महाशग्रं सृक्ता करभुवि पतानो रुचिषे ददश्चूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुतं त्वां समदनोत् कलन्माये माया त्वयि किल जगन्मोहन करीः भवचक्रं ज्योतिष्कणलवनिपातेन विदुते ततो मायाचक्रे विदधगणरोषान्तमनसं गरिष्ठाभिर्मुष्टिप्रगुरुधिप्रविघ्नन्तमसुरम्
स्वापादाङ्गुष्ठेन श्रवणपदमूलनिरवतिः महाकायस्तोयन्दवचरणपादब्रह्मदितः कलत्रप्तो वक्त्रा तबत दृशिभिः श्लाघितः अतिकी तदा त्वामुद्दाम प्रमतरपरविद्योदिहृदयाः मुनीन्द्रासान्त्राभिस्तुति प्रणुवन्नध्वरतनुम् द्विचिच्छन्तो रोमस्वभिकुचगणसक्षुगिघृतम् चतुर्होदारोङ्घ्रौ सृक्कभिवतने चोत्तरयिठा ग्रहा जिह्वायान्ते परपुरुषकर्णे च समासाः विपो सोमो वीर्यौ वरदकलदेशभ्युपसतः मुनीन्द्रैरिद्यास्तवनमुखरैर्मोदितमनाः मगीयस्या मूर्त्या विमलधरकीर्त्या च विलसन् स्वधिष्ठिन्यं सम्प्राप्तः सुकरसविहारी मधुरिपो नृन्द्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ चतुर्दशं दशकं कपिलोपाख्यानम्। सामनुस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते गदयन् सुखं निनाय समये खलु तत्र कर्दमाख्यः दृगिणच्चाय भवस्तदीयवाचा धृतसर्करसो निसर्गरम्यं भगवं त्वामयुतं समासिवेशे शिवे शिशेवे गरुडोपरि कालमेघगम्भ्रं विलसत्केलिसरोजपाणिपद्मम् अतितोल्लसिताननौ विभो त्वं वपुराविष्कुरेष्म गर्दमाय सुवते पुलकावृताय तस्मै मनुपुत्री दयितां नवाभिपुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गधूः समनुच्चतरूपया महिष्या गुणवत्या सदया च देवहूद्या भवदीरित नारदोपदिष्टक समगाद्गर्तममगाधी मकादिं प्रदीक्षम् मकादिप्रदीक्षम् मनुनो बहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्शननिवृतोऽपि तस्यां दृढशुश्रूषणया ततौ प्रसादम् स पुनस्त्वत्पासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्गुलो नवात्मा ह्यहरद्देवपदेषु देवहूद्या सदवर्षमदद्विधीत्य सोऽयं नवकन्या समवाप्य धन्यरूपः वनयाय समुद्यदोऽभिकान्ता हितकृद्वज्जनो नो सुखेन्य वात्सीत् निजभर्तृगिरा भवन्निषेवा निरदायामततेव देवहूद्यां कपिलत्वमजायता जनानां
प्रतयिष्यन् परमात्म तद्वविद्याम् अणमेयुषि गर्दमे प्रसन्ने मद सर्वस्वमुपादिशन् जनन्ये कपिलात्मक वायुमन्दिरेश द्वदरिन् त्वं परिपाहि मां गतौगात् इति श्रीमन्नारायणीये कपिलोपाख्यानं वर्णनं नाम चतुर्थं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। हथ पञ्चदशं दशकम् कपिलोपदेशः। मदीरगुणशक्ता बन्धकृद्देशशक्ता त्वमृदकृदु परुन्ते भक्तियोगस्तु शक्तिम् मगधनुगमलप्या भक्तिरेवात्र साध्या कपिलधनुरिति त्वं देवहूद्यै नगादीः प्रकृति मगधहंकारा च मात्रा च भूतान् ह्यभिहृदपि ददाक्षि पुरुषः पञ्चविंशः इति विदित विभागो मुच्यतेऽसौ प्रकृत्या कपिलधनुरिति त्वं देवहूद्यै नगादीः प्रकृतिगणगुणगैर्नाजते पूरुषोऽयं यदि तु जद् यदि तु सजति तस्यां तद्गुणातं भजेरन् मदन भजन तद्वालोषणै साप्यभेयात् कपिलधनुरिति त्वं देवहूद्यै नगादीः विमल मधुरुबाध्यैरासनाद्यैर्मदङ्गम् गरुड समधिरूढन् दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलये तानुवेलं कपिलधनुर्दिद्वन् देवहूद्यै नगादीः मम गुणगणलीला कार्णनैः कीर्तनाद्यैः मयूसुरसरितोकप्रत्यचिद्धानुवृद्धिः भवति परमभक्तिः सागि मृत्यो विजेद्री कपिलधनुरिति त्वं देवहूद्यै नगादीः अगल बकुल हिंसा सञ्चितार्थै कुटुम्बं प्रतिदिनमनुपुष्णन् त्रिचितो बाललाली विशदिः गृहसक्तो यातनां मय्यभक्तः कपिलधनुरिति त्वं देवहूद्यै नगादीः इवति जडरकिन्नो जातबोधोऽप्यघाण्टे प्रसवकलितबोधपीडयोल्लङ्घ्य बाल्यम् पुनरपि पदमुख्यत्येव तारुण्यकाले कपिलधनुरिति त्वं देवहूद्यै नगादीः पितृशुरगणयाजी धार्मिको योगगृहस्थः सत्सन्निपतति काले दक्षिणात् ओबगामी मकिनिगिधमकामं कर्मदोदः पदार्थं कपिलधनुरिति त्वं देवहूद्यै नगादीः इति सुविदितवेद्यां देवहे देवहूतिं हृदनुदिम् अनुग्रहय त्वं गतो योगी संकैः विमल मदिरतासौ भक्तियोगेन मुक्ता त्वं जनहितार्थौ वर्तसे प्रागुदिश्याम् परम किमु बहूत्या त्वत्पदाम्भोजभक्तिं सकल भय विनोद्रीं सर्वकामोपनेद्रीं वदति कल दृढं द्वन् तद्विधूय मयान्मे कुरु भवन पुरेश द्वैयुपादस्त्वभक्तिम्
इति श्रीमन्नारायणीये त्रिकपिल उपदेशं नाम पञ्चदशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्जदनयोधमनोतनूजां लप्ता प्रहूतिमिगशोट्यचापकन्याः। धर्मे त्रयोदश ददौ पितृषस्वताञ्च स्वाहाम् अभिर्भुजी सतीं गिरिचेत्वदंशे। मूर्तिर्धर्मगृहिणी सुशिवेव भवन्तं नारायणं नरसकं महिधानुभावम्। यज्जन्मनि प्रमुदिता कृतदूर्यघोषाः पुष्पोत्करान् प्रभवृषुर्मुनुः सुरौघाः। दैत्यं सहस्रकवचं कवचैपरीतं सागस्रवत्सर तपः समराभिलव्यैः। पर्याय निर्मित तपः समरौ भवन्तौ शिष्टैर्गङ्कडममुन् निहतां सलीलम्। अन्वाचरन्नुपदिशन्नभिमोक्षधर्मं त्वं प्रातृमान् बदरिकाश्रमद्यवासीः। चक्रोधते शमतपोबल निस्सहात्मा दिव्याङ्गना परिवृत्तं प्रजिकायमारम्। कामो वसन्तमलयानिलबन्धुशाली कान्ता कटाक्ष विचिगैर्विकसद्विलासैः। विद्यन्मुहुर्मुहुरगम्ब मुदीक्ष सत्त्वां पीतत्वयाद जगते मृदुहासभाजा। पीत्यालमङ्गज वसन्त सुराङ्गनावक मन्मानसं द्विग जुषूत्वमिति ब्रुवानक। तं विश्वमयेन परितस्त्वतामदैशां प्रादर्श्य स्वपरिचारक कादराशीः। सम्मोहनाय मिलिता मदनातयस्ते त्वत्तासिका परिमलै किल मोहमापुः। दत्तां त्वया च जगृहुस्त्रभयैव सर्वः सर्वासि कर्वशमनीम्। तद्दां त्वया च जगृहुस्त्रभयैव सर्वः सर्वासि गर्वशमनीं पुनरुर्वशीं ताम्। दृष्ट्वोर्वशीं तव गदां च निशम्य चक्रक पर्याकुलो जनिभवन् महिमावमर्शात्। एवं प्रशान्तरमणि यत्रावतारात् तत्तोदिगो वरद कृष्ण धनुस्त्वमेव। दक्षस्तुतातुरधिलालनया रजोन्दक नाद्याधृतस्त्वयि च कष्टमशान्तिरासीद्। यो निव्यरुन्त स भवद्धनुमेष शर्वम् यज्ञे च वैरपिशुने त्वथाव्यमानीत्। कृद्देशसमर्दितमगसत् कृत्तशीर्षक देवप्रसादित हराधदलप्तजीवक दद्भूरि दत्क्रदुवर पुनराभशान्तिं क्षान्तिं सत्त्वं प्रशान्तिकरभागि मरुत्पुरेश। इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति। षोडशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम्। उद्दानपादनिर्भदेर्मनुनन्दनस्य जाया बभूव सुरुचिर्निधरामभीष्टा अन्यासुनीधृति भर्तुरणादृशा धृता सा त्वामेव
नित्यमगदिस् चरणं गताभूत् अङ्गे पुदुसुरुचि पुत्रकमुत्तमं तं दृष्ट्वा ध्रुवकिल सुनीतिसुतोतिरोक्षयन् आशिक्षिपे किल सुतरां सुरुच्या दुःसन्ध्यजा खलु भवत् विमुखैरसूया त्वन्मोहितोऽपि दरिपश्यति धारवच्छे दूरं दृप्तिनिगदस्गतो निजाम्बा स्वकर्म गदिशन्त्रणाय पुंसां त्वत्पादमेव शरणं शुशिवे शशंस आकर्ण्यसोऽभिभवदर्शननिश्चिदात्मा मानी निरेद्य नगरात् किल पञ्चवर्षग सन्दृष्टनारत निवेदित मन्द्रमार्गग त्वामाररात तपसा मधुगाणनान्ते ताते विषण्णहृतयेन गरीङ्गतेन श्रीनारदेन परिशान्विद चिद्दवृद्धौ पालत्वदर्पितमनाक्रमवर्तितेन निन्ये कठोरतपसा किल पञ्चमासा तावत् तपोबलनिरुज्वसिते दिगन्ते देवार्तितस्तव मुदयन् करुणार्धचेताः तत्रूपचित्रसनिलीनमदे पुरस्तात् आविर्बभूवित विपु गरुडादिरूढः त्वद्दर्शनप्रमदभारतरङ्कितं तं दृग्भ्यां निमग्नमिव रूपरसायनेते दुष्टूषमानमवगम्य कपोलदेशे सम्पृष्टवानसि धरणे तथादरेण तावत् विबोध विमलं प्रणुवन्तमेनम् आभाषास्तात्त्वमवगम्य तदीयभावम् राज्यं शिरसमनुभूय भजस्व भूयग सर्वे तरन् ध्रुवपतौ विनिवृद्धिहीनम् इत्युषित्वयि गते निरुपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताधे कते च वनमादृत राज्यभारक यक्षेण देवनिगते पुनरुत्तमेऽस्मिन् यक्षै स युद्धनिरतो विरदो मनुज्ञा शान्त्या सान्त्या प्रसन्नहृदया धनदानुभेदा तद्भक्तिमेव सदृढामवृणोन् महात्मा अन्ते भवत्पुरुषनीत विमानयातक मात्रा समन्द्रुवपति मुदितोऽयमास्ते एवं सवभृत्य जनपालनलोलधीस्त्वं वातालयातिपनिरिन्दि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टादशं दशकम् भृतुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्यौ व्यजनिसुतः सवेन नामा तद्दोषव्यदितमधिसराजवर्यक तत्पादे निगितमनावणङ्गदोऽभूत् पापो भिक्षितितलपालनाय वेनक पौरात्यैरुपनिहितः कठोरवीर्यक सर्वेभ्यो निजफलमेव सम्प्रशंसन् पूचक्रे तव यजान्ययन्यरौसीत् सम्प्राप्ते हितगदनाय तापसौखे मध्योऽन्ये भुवनपतिर्न गच्छनेति त्वन्निन्दावचनपरे मुनीश्वरैस्तैः चाभाक्नौ सलप्
पतसामनायि वेनः तन्नाशात् कलजनभिरुगै मुनीन्द्रैः तन्मात्रा शिरपरिरक्षिते तदङ्गे त्यक्तागे परिमदिदाददोरुदण्डात् दोर्दण्डे परिमदिते त्वमाविरासीः विख्यातपृथुरिति तापसोपतिष्ठैः सूदात्तैः परिणुतभावि भूरिवीर्यः वेनात्या कपलितसम्पदं दरिद्रीन् आक्रान्तान् निजधनुषा समामकार्षीः भूयत्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारु भाजनेषु अण्णादीन्यपिलषितानि यानि तानि स्वच्छन्तं सुरभिधानु मधुद् हस्त्वम् आत्मानैर्यजति मगैत्वयि त्रिधामन् आरब्धे शततमवाचि मे तया के पर्तालुशतमकसत्य निवेशः नीचवेशः हृद्वाचन् तव दनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुद्धाने कमलभवेव क्रोत्तः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वं दद्दद्भौ तद्दद्धौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विगितपदकथाभिदेव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐज्येष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं चणकमुखोदितं तथानक स्वात्मानं स्वयमकमो मनान्तसेवी तद्दादृक्पृथुवपुरीश सत्वरं मे रोखौगं प्रशमय वादकेकवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ एकोनविंशं दशकम् प्राचेदसगधानुवर्णनम् पृतोस्तु नप्ता पृथुधर्मकर्मटक प्राचीनभर्गिर्युवतौ शतधृतौ प्रच्छेदसो नाम सुश्चेतससुतान् अजीजनत्वत्करुणाङ्कुरानिव पिदुःशिक्षुक्षा निरतस्य शासनात् भवत्तपस्या प्रथा दशाभिते पयोनितिं पश्चिममेत्य तद्धडे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरप्रचेदसाम् उपादिशद्भक्ततमस्त तमस्तव स्तवम् स्तवं जपन्तस्तममे जलान्तरे भवन्तमासो विषितायुतं समाः भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुवन्न शीघ्रता तपोभिरेषामधिमातवर्तिभिः ययज्ञहिंसा निरदोभिपाविदः पिताभिदेशां कृगयादनारदः प्रदर्शितात्मा भवदात्मधाययौ कृपाफलेनैव
प्रशेतसां प्रकाशमाकापदगेन्द्रवाहनः विराजिचक्रादिवरायुतां सुबिगी भुजा पृष्ठाभिरुदञ्चित्तत्युतिः प्रचेदसां तव वदया च तामपि त्वमेव कारुण्यपरात् वरानधाः भवद्विचिन्ताभिशिवाय देहिनां भवत्वसौ रुद्रनुदिच्च कामता अवाप्यघान्तां तनयां महीरुकां दयारमत्वं दशलक्ष वत्सरीं सुतोस्तु तक्षो ननु दक्षणाश्मां प्रयास्यपेदी नयगतो मुतैव तान् तदच्यते पूदलरोदिनस्तरून् क्रुद्धा दहन्तो द्रुहिणेन वारिताः द्रुमै च तत्तां तनयामवाप्यतां त्वदुःखकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुदं कृतात्वराः प्रसेदसो नारदलप्तया धिया अवापुराणन्तपदं तदा विदधः त्वमीशवा त्वमीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्रचादेशत्स गतानुवर्ण् इति श्रीमन्नारायणाये प्राचाते शतगतानुवर्णनं नाम एकोनविंशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ विंशतितमं दशकम् दशकम् ऋषभयोगीश्वरचरितवर्णनम् प्रियवरदस्य प्रियपुत्रभूतात् आग्नेत्रराजदुदितो हि नाभिः त्वां दृष्टवान् इष्टतमिष्टिमध्ये तदैव तुष्टे कृतयज्ञकर्मा अभिष्ठुतस्तत्र मुनीश्वरै त्वां राज्ञः स्वतुल्यं सुदमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवानः तिरोददा पर्यिषि विश्वमूर्ते नाभिप्रियाया मतमेरुतेव्यां त्वमं चतुभू ऋषभाभितानक अलोकसामान्य गुणप्रभाव प्रभावितेशेषजन प्रमोदक त्वयि त्रिलोकी पृथिराज्यभारं नितायनाभिस्सक मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी तदखिलानन्दपदं पदन्ते इन्द्रत्वदुष्कर्षकृतादमर्षात् ववर्षनास्मिन् जनापवर्षे यथा तदा त्वं निजयोगशक्त्या स्ववर्षमेण व्यददाः सुवर्षम् जितेन्द्र तत्तां कमनीं जयन्तीम् अदोत्वहन्ना आत्मरदाशयोऽपि अजीजनतत्र सदं धनुजान् येषां क्षितीशो भरदोग्रजन्मा नवा भवन् योगिवराण्यवान्ये त्वापालयन् घण्टान् सैगात्वसीदस्तव शेषपुत्राः तपो बलात् भूसुरभूयमीयुः उक्ता सुदेव्योत मुनीन्द्रमध्ये भक्तिन्विदमुक्तिमार्गम् स्वयं गतः पराम अंस्य वृद्धिम् अतो जडोन्मत्तपिशाच
चर्याम् परात्मबोधोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विकचारकृत्स्ना महीमहीनात्म रसाभिलीनः चयूव्रतङ्को मृगकाकचर्यां शिरञ्चरणाभ्यपरं स्वरूपं दवाहृदाङ्ग कुटकाशले त्वं तापान् ममापाकुरु वातनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनम् नाम विंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकविंशतितमं दशकं जम्बोद्विबादिषु भगवदुपासना प्रकारवर्णनम् मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रतानवनिता जनमात्रभाजी शर्वेण मन्द्रनुदिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राच नामकलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्तकूटनिगमोद्धरणप्रवीणं ध्यायामि देव अयर्षीष धनुं भवन्तं ध्यायामि दक्षिणकते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषै परिवेश्यमानम् उद्धुङ्गशान्ततवलाकृतिमेक सुन्दञ्ज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रदिशि ललिलात्मनि केतुमाले लीलाविशेषललितं सिमितशोभनाङ्गं लक्ष्म्या प्रजापतिसुदैश्च निषेव्यमानं तस्या प्रियाय धृतकाम धनुं भजे त्वं रम्येऽप्युदिशि खलु रम्यकनाम्नि वर्षे तत्वर्षणातमनुवर्य सपर्यमाणम् भक्तैकवत्सलममस्त्रहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षं हिरण्यमय समाग्वय मौद्धराहम् आसीनमद्रिधृति कर्मट कामढाङ्गम् संसेवते पितृगण प्रवरोर्यमायं तं त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्जोत्तरेषु गुरुषु प्रियाया धरण्या संसेवितो मकितमन्द्रनुदिप्रभेदैः दंष्ट्राग्रकृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञुनुद यज्ञवरागमूर्ते यां यां दिशं भजति किं पुरुषाख्य वर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमात्मुदरूपशाली रामात्मक परिलशन् परिभाहि विष्णु श्रीनारदेन सग भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानक आकल्पकालमिग जादु जनाभिरक्षी नारायणो नरसुख परिपाहि भूमन् प्लाक्षोर्करूपमयि साल्मल इन्दुरूपं द्विभे भजन्ति कुशनामणि वह्निरूपम् क्रौञ्चेम्बुरूपमदवायुमयं च चाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वै ध्रुवादिपृडुभृगैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभि
कल्प्यमानैः त्वं शिंशुमरावपुषा मखतामुपास्यक सन्ध्यासुरुन्दिनरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोकैककुण्डलविराजि सहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरघतान् गुरुखेहनाथ इति श्रीमन्नारायणीये जम्बुद्दीपादिषु भगवत् उपासना प्रकार वर्णनं नाग एकविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वाविंशतितमं दशकम् अजोमिलो भाग्यानम् अजोमिलो नाम मगेसुरपुरा शरन् विपो धर्मपदान् कृगाश्रमी कुरोर्गिराघाननमेत्य दृष्टवान् सुदृष्टशीलां कुलढां मताकुलम् तदप्रशान्तोऽभिददाहृदाशयक स्वधर्ममुद्धृज्य तया समारमन् अधर्मकारी तशमो भवन् पुनः तदौ भवन्नामयुते सुते रतिं समृद्धिकाले यमराज किङ्करान् भयङ्करां स्त्रीन् अभिलक्षयन् पिया पुरामणाद्वस्मृतिवासना बलात् जुहावनारायण नामकं सुतं दुराशयस्यापि तदाध्वनिर्गतद्वदीय नामाक्षर मात्र वैभवात् प्रोबिबे दुर्भवदीय पार्षदाचक तदुर्भुजापीजपडा मनोरमाः अमुञ्च शम्पा च विकर्षतो पटा विमुञ्चदेद्या रुदुदुर्पलाधमी निवारिदास्ते च भवः शनैस्तथा तदीयपापं निगिलन्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृते विभो दण्डनमस्ति पण्डिताः न निष्कृतिक्किं न निष्कृतिक्युविदिता भवादृशाम् इति प्रबोधत्पुरुषा बभाषिरे श्रुति समृद्धि श्रुति समृद्धिभ्यौ विगिता व्रतादयः पुनन्ति पावन्न लुनन्ति वासनाम् अनन्तसेवा तु निगृन्तति त्वयि इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृति कृता यदगृहीन्नाम पयाकुलो हरेः इति प्रवोदत्पुरुषा बभाषिरे नृणाम भूत्याभिमुकुन्द दगत्य गौहान् महिमास्य दादृशः यदाग्निरेदांसि यदौषधं गतान् इति प्रवोदत्पुरुषा बभाषिरे इदीरिदर्यां यपडैरपाश्रुते भवत्पडाणां च गणे दिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्राभिभवत्पडैरसौ स्वगिङ्किरावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति त्विगीयभृद्यान् शिशुक्षुतुच्चैः तदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजोमिलो भाग्याणं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते हत त्रयोविंशतितमं दशकम्
दक्षचरितं चित्रकेतुभाख्यानं च प्राचा प्राचेदसस्तु भगवन्नपरो हि दक्षक त्वत्सेवनो विदितसर्गविवृतिकामक आविर्बभूविद तदा लसतष्टबाहुः तस्मै वरं ददिततां च वतूमसिग्नि दस्यात्मजात्वयुधमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमाबुः नैकत्र वासमृषिषिये समुमोच शापम् भक्तोत्तमध्वऋषिरनुग्रहमेव मेने षष्ट्या तदो दुगिदृभिः कुलौघान् दौवित्रसूनुर्दरदस्य स विश्वरूपक तत्सोतरवर्मितमचापयदिन्द्रमाजौ देवद्वितीयमहिमा खलु सर्वचैत्रक पराक्सूरसेन विषये किल चित्रकेतुः पुत्रा गृही नृपतिरङ्गिरसप्रभावात् लप्त्वैकपुत्रमद तत्र हदे सपत्नी शङ्कैरमुज्य वचस्तव माययासौ तन्नारदत् सममङ्गिरसा तयालुः सम्प्राप्य तावदुपदर्श्य सुदस्य जीवम् कस्यामि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्शनवितौ नृपतिं नयुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोदलप्त्वा तोषाय शेषवपुषे ननु ते तपस्यन् विद्याधराधिपतितां सखी सप्तरात्रे लप्त्वाप्यकुण्डमदिरन्व भजद्भवन्तम् तस्मै मृणालनतवलेन सहस्रशीर्ष्णा रूपेण भक्तनुदि सिद्ध गणावृतेन प्रादुर्भवन चिरतो नुनुदि विप्रसन्नक तद्वात्म तद्वमनुगृह्य धिरोतधात त्वद्भक्तमौलिरदसोऽपि सलक्षलक्षं वर्षाणि अश्रुलमणा भुवनेषु कामम् सङ्ख्यापयन् गुणगणं तव सुन्दरीभिः सङ्गादिरेकरहितो ललितं चचार अद्यन्तशङ्कविलयाय भवत्प्रणुन्नक नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्गकृतवल्लभ मङ्गजारीं तं शङ्करं परिहसन्नु मयाभिक्षेपे निःसम्भ्रमत्वयमयाचित चापमोक्षक वृद्धासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वगदनैः समरे विचित्रं चत्रोरभि भ्रममपास्य गतपतन्ते त्वत्सेवनो दिदीन्द्रवतोऽध्यतापि तान् प्रत्युरेन्द्र सुहृतो मरुतोऽपि लेपे दुष्टासयोऽपि सुपतैव भवन्निषेवा तद्धातृसु त्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतु उपाख्यानं च 3विंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।